सिंहासनेश्वरी चिदग्निकुण्ड सम्भूता देवकार्य समुद्यता उद्यद्भानु सहस्राभा चतुर्बाहु समन्विता रागस्वरूप पासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षु कोदण्ड पञ्चतन्मात्र सायका निजारुण प्रभापूर मज्जत् ब्रह्माण्ड मण्डला चम्पकाशोक पुन्नाग सौगन्धिकल सत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्र विभ्राज दलिकस्थल शोभिता मुखचन्द्र कलङ्काभ मृगनाभि विशेषका वदन स्मर माङ्गल्य गृहतोरण चिल्लिका वक्त्रलक्ष्मी परीवाह चलन्मीनाभलोचना नवचम्पक पुष्पाभ नासा दण्ड विराजिता ताराकान्ति तिरस्कारि नासाभरण भासुरा कदम्ब मञ्जरी क्लुप्त कर्णपूर मनोहरा।